ॐ नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमादरणीयान् पदवाक्यप्रमाणपारावारिणान् अस्मद् गुरुचरणान् अथ च अस्माकं सर्वेषां पूज्यान् स्वामिचरणान् साष्टांगं प्रणिपत्य अद्यतनं व्याख्यानं प्रारभ्यते। पूर्वेद्युः अनुबन्धचतुष्टयस्य निरूपणं संजातमासीत्। अद्य अ इ उण इत्यादि सूत्राणां संज्ञासूत्रत्वं, विधिसूत्रत्वं, परिभाषासूत्रत्वं, अधिकारसूत्रत्वं, अतिदेशसूत्रत्वं वा इति विचारः शेखर ग्रंथ दिशा करिष्यते। सिद्धांत कौमुद्यां भट्टोजि दीक्षितैः इति माहेश्वराणि सूत्राण्यणादि संज्ञार्थानि इत्युक्तम्। अ इ उण इत्यादि सूत्राणि उपक्रम्य सिद्धांत कौमुद्यां इयं पंक्तिः भट्टोजि दीक्षितेन उल्लिखिता वर्तते। तस्याः पंक्तेः सामान्यतः अर्थः इमानि चतुर्दशानि भगवतः महेश्वरात् लब्धानि सूत्राणि अनादि संज्ञार्थानि वर्तन्ते। किंतु अष्टाध्याय्यां षड्विधानि सूत्राणि वर्तन्ते। तद्यथा संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम्। सूत्रलक्षणम् इत्युक्ते सूत्रस्वरूपम्। तर्हि षड्विधानि सूत्रस्वरूपाणि अष्टाध्याय्याम् उपलभ्यन्ते। तत्र संज्ञा सूत्रस्य किं लक्षणं? तर्हि वृत्तिपरिच्छेदकत्वं, शक्तिग्राहकत्वं वा संज्ञा सूत्रत्वं। यत् सूत्रं शक्तिग्रहं कारयति तत् सूत्रं संज्ञा सूत्रमिति कथ्यते। शक्तिग्रहः इत्युक्ते अस्य पदस्य अस्मिन् अर्थे शक्तिः।
इदं पदम् अस्मिन् अर्थे शक्तम् अनेन पदेन अयम् अर्थो बोधव्यः इति शक्तिग्रहस्य स्वरूपं वर्तते। यथा अदेङ्गुणः वृद्धिरादैच् इत्यादीनि सूत्राणि संज्ञा सूत्राणि वर्तन्ते। कथं लोके दर्शनान्तरे वा गुणपदेन अन्यः अर्थः अभीष्टः। न्यायदर्शने 24 गुणाः, सांख्यदर्शने सत्वतम रजो गुणाः, किंतु व्याकरण शास्त्रे सह अर्थः न अभीष्टः। अत्र गुण शब्देन आदेङ् रूपः अर्थः बोधव्यः। आदेङ् रूपः अर्थ एव गुण शब्देन ग्राह्यः। अमुम् अर्थम् आदेङ् गुणः इति सूत्रं बोधयति। एवमेव वृद्धि शब्देन आदैच रूपः अर्थः बोधव्यः। तर्हि वृद्धिपदस्य आदैच रूपे अर्थे शक्तिं बोधयति वृद्धिरादैच इति सूत्रम्। अतः वृद्धिरादैच अदेङ् गुणः इत्यादि सूत्राणां संज्ञा सूत्रत्वम्। परिभाषा सूत्रत्वं नाम अनियमे नियमकारिणी परिभाषा इति सामान्यतः लक्षणम्। नियम शब्दस्य अत्र अर्थः लक्षण घटक नियम शब्दस्य अर्थः व्यवस्था, तथा सति अनियमे इत्युक्ते अव्यवस्थायां नियमकारिणी व्यवस्थाकारिणी परिभाषा। तर्हि यत् सूत्रम् अनियमे सति अव्यवस्थायां सत्यां नियमं करोति व्यवस्थां करोति तत् सूत्रं परिभाषा सूत्रम् इति कथ्यते। यथा तस्मिन् इति निर्दिष्टे पूर्वस्य अधः सूत्रं परिभाषा सूत्रं वर्तते। अत्र परिभाषा सूत्र लक्षणं संघटते। कथं तस्मिन् इति निर्दिष्टे पूर्वस्य अस्याः परिभाषायाः इको यणचि इत्यादि सूत्रेषु उपस्थितिः भवति। यावत् इको यणचि इति सूत्रे तस्मिन् इति निर्दिष्टे पूर्वस्य अस्याः परिभाषायाः उपस्थितिः न भवति तावत् पर्यन्तम् इको यणचि इति सूत्रस्य अप्रामाण्य ज्ञानानास्कन्दित बोधः न जायते। पश्यन्तु, इको यणचि इति त्रिपदात्मकं सूत्रं वर्तते। तत्र इकः इति षष्ठ्यन्तं पदं, यण इति प्रथमान्तं पदं, अचि इति सप्तम्यन्तं पदम्। एवञ्च सूत्रघटकपदैः कः अर्थः लभमानः वर्तते चेत् अचि इत्यत्र औपश्लेषिकाधिकरण सप्तमी औपश्लेषिकाधिकरण बोधक सप्तमी वर्तते। तथा च अजुप्श्लिष्टस्य इकः स्थाने यण भवति। एतादृशः सूत्रार्थः सूत्रघटक पदैः लब्धः। उपश्लेषश्च पूर्वापर व्यवहिताव्यवहित उभय साधारणं भवति। उपश्लेषः इत्युक्ते सामीप्य संबंधः, तत्कृतम् औपश्लेषिकम्। तर्हि सामीप्यं पूर्वापर व्यवहिताव्यवहित
उभय साधारणं वर्तते। यथा भवतां पुरतः दूरभाषयन्त्रं वर्तते, तर्हि दूरभाषयन्त्रेण सह भवतां सामीप्यसम्बन्धः वर्तते। पृष्ठे आसन्दिका अस्ति, चेयर, तेन आसन्दिका पदार्थेन साकमपि भवतां सामीप्यसम्बन्धः वर्तते। एवञ्च पूर्वापर उभय साधारणम् उपश्लेषः भवति। एवमेव व्यवहिताव्यवहित इत्युक्ते भवतां गृहस्य व्यवहितं किञ्चित् गृहम् अस्ति, तद् गृहं भवतां गृहस्य समीपे अस्ति इति उच्यते। अव्यवहितं यद् गृहं वर्तते तदपि समीपे अस्ति, तर्हि सामीप्यं व्यवहिताव्यवहित उभय साधारणं भवति। तर्हि उपश्लेषस्य व्यवहिताव्यवहित पूर्वापर उभय साधारणत्वात् अजुप्श्लिष्टस्य इकस्थाने यण् स्यात् इति अर्थे जाते सति सुधी उपास्यः अस्यां स्थितौ अत्र त्रयः इकपदबोध्याः वर्णाः वर्तन्ते। सकारोत्तरवर्ती उकारः, धकारोत्तरवर्ती ईकारः, उपास्य घटक उकारश्च। एवञ्च यदि इकपदेन सकारोत्तरवर्ती उकारः गृह्यते, अचपदेन धकारोत्तरवर्ती इकारः, तर्हि अजुप्श्लिष्टः इकपदबोध्यः सकारोत्तरवर्ती उकारः अस्ति, तस्य स्थाने यणादेशः प्राप्तः। यद्यपि अत्र धकारः व्यवधायकः वर्तते, तथापि सामीप्यं व्यवहितम् अपि भवति, व्यवधाने सत्यपि सामीप्य संबंधः भवति। एवञ्च अत्र धकारस्य व्यधायकस्य सत्वेपि इकार रूप अजुप्श्लिष्टत्वं सकारोत्तरवर्ती उकारे अस्ति, अतः उकारस्य स्थाने यणादेशः प्राप्तः। एवमेव यदि इकपदेन धकारोत्तरवर्ती ईकारः गृह्यते, अचपदेन सकारोत्तरवर्ती उकारः, तर्हि सामीप्यं पूर्वापर उभय साधारणं भवति इति कृत्वा सकारोत्तरवर्ती उकार सामीप्यं धकारोत्तरवर्ती ईकारे वर्तते इति कृत्वा धकारोत्तरवर्तिनः ईकारस्य स्थाने यणादेशः प्राप्तः। यदि अच शब्देन उपास्य घटक उकारः गृहीतः इक शब्देन धकारोत्तरवर्तीकारः, तर्हि अत्र अव्यवधानमस्ति, अतः धकारोत्तरवर्ती ईकारस्य स्थाने पुनः यणादेशः प्राप्तः। उपास्य घटक उकारः यदि इक शब्देन गृह्यते, तर्हि पकारोत्तरवर्ती यः आकारः वर्तते स अच् भवति, अतः अच् पकारोत्तरवर्ती आकारः तद उपसृष्टः इकपदबोध्यः वर्तते उपास्य घटक उकारः, तस्य स्थाने यणादेशः प्राप्यते। तर्हि तस्मिन् इति निर्दिष्टे पूर्वस्य अस्याः परिभाषायाः उपस्थित्यभावे सुधी उपास्य इत्यत्र त्रयाणां वर्णानां स्थाने यणादेशः प्राप्तः। सकारोत्तरवर्ती उकारस्य स्थाने, धकारोत्तरवर्ती ईकारस्य स्थाने, उपास्य घटक उकारस्य स्थाने च। इष्यते तु धकारोत्तरवर्ती ईकारस्य एव स्थाने यणादेशः, तेनैव इष्टं साधयितुं शक्यते। किन्तु अधुना सूत्रेण तथा अर्थः न लभ्यते, येन धकारोत्तरवर्ती ईकारस्य स्थाने एव यणादेशः प्राप्नुयात् इति कृत्वा अत्र अव्यवस्था वर्तते।
अव्यवस्था नाम यदि इष्टं न सिद्ध्यति अनिष्टं च प्रसज्यते तदा एव अव्यवस्था इत्युच्यते। यद् भवताम् इष्टं वर्तते तद् इष्टं न सिद्ध्यति अनिष्टं च प्रसज्यते तदा अव्यवस्था अस्ति इति उच्यते। यथा द्वे आसन्दिके स्तः, तत्र 5 जनाः भवतां गृहे आगताः, तर्हि द्वयोः आसन्दिकयोः उपरि द्वौ एव पुरुषौ स्थातुं शक्नुतः, 5 पुरुषाः स्थातुं नैव शक्नुवन्ति, अतः तत्र उपवेशनस्य अव्यवस्था अस्ति इति उच्यते। अत्र प्रकृतस्थले धकारोत्तरवर्ती ईकारस्य स्थाने एव यणादेशः इष्यते, किन्तु अधुना त्रयाणां वर्णानां स्थाने यणादेशः प्राप्यते। कथमस्य वर्णस्य स्थाने यणादेशः इति तु निर्णयः नास्ति। सर्वेषां त्रयाणां वर्णानां स्थाने यणादेशः यदि क्रियते तदा इष्टं न सिद्ध्यति, अनिष्टं रूपं स्यात्, अतः अत्र अव्यवस्था जाता। अस्यां च अव्यवस्थायां व्यवस्थां कारयति इको यणचि इति तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रम्। कथं? तस्मिन् इति निर्दिष्टे पूर्वस्य अस्य सूत्रस्य अर्थः औपश्लेषिकाधिकरण बोधक सप्तम्यन्त पद घटिते शास्त्रे निर्दिष्टे पूर्वस्य इति पदद्वयम् उपतिष्ठते। तर्हि अचित्यत्र या सप्तमी सा औपश्लेषिकाधिकरण बोधक सप्तमी वर्तते। तर्हि औपश्लेषिकाधिकरण बोधक सप्तम्यन्तं पदम् अचिति पदम् तत्पद घटितं शास्त्रम् इको यणचि इति शास्त्रम् तस्मिन् शास्त्रे निर्दिष्टे पूर्वस्य इति पदद्वयम् उपतिष्ठते। एवञ्च अधुना इकः यण अचि निर्दिष्टे पूर्वस्य इति वाक्य योजना संजाता। तस्मिन् इति निर्दिष्टे पूर्वस्य अनेन शास्त्रेण यदा निर्दिष्टे पूर्वस्य इति पदद्वयम् उपस्थापितं तथा सति इकः यण अचि निर्दिष्टे पूर्वस्य इति वाक्य योजना संजाता। अधुना निर्दिष्टे इति सप्तम्यन्तं पदमस्ति, अचि इत्यपि सप्तम्यन्तं पदं वर्तते, अतः निर्दिष्ट पदार्थस्य अच पदार्थेन सह अन्वयः उभयोः सप्तम्यन्तत्वात्। इकः इति षष्ठ्यन्तं पदमस्ति, पूर्वस्य इत्यपि षष्ठ्यन्तं पदमस्ति, अतः पूर्व पदार्थस्य इक पदार्थेन साकम् अन्वयः अन्वये सति अधुना इको यणचि इति सूत्रस्य अर्थः जायते अजव्यवहित पूर्वत्व विशिष्टस्य इकः स्थाने यण भवति। अधुना इदानीं त्रयाणां वर्णानां स्थाने यणादेशस्य प्राप्तिः न भवति। कथं? यदि इक पदेन सकारोत्तरवर्ती उकारः गृह्यते तर्हि तदव्यवहित पूर्वत्व विशिष्टस्य सकारस्य सत्वात् तत्र न तु अच पदमस्ति न वा इक पदमस्ति, अतः तस्य स्थाने यणादेशः न जायते। यदि अच पदेन धकारोत्तरवर्ती इकारः गृह्यते इक पदेन सकारोत्तरवर्ती उकारः तर्हि अच भवति धकारोत्तरवर्ती इकारः तत् अव्यवहित पूर्वत्व विशिष्टः इक पद बोध्यः उकारः नास्ति, मध्ये धकार व्यवधान सत्वा धकारः व्यवधायः कः वर्तते, अतः उकारस्य स्थानेपि यणादेशस्य प्राप्तिः न भवति। अधुना उपास्य घटक उकारस्य स्थानेपि यणादेशस्य प्राप्तिः न वर्तते। कथं? अच पदेन यदि पकारोत्तरवर्ती आकारः गृहीतः तर्हि तदव्यवहित पूर्वत्व विशिष्टः इकपद बुद्ध्यः उपास्य घटक उकारः नास्ति, मध्ये पकारस्य व्यवधानं वर्तते। अतः अंतो गत्वा पारिशेषात् इक शब्देन धकारोत्तरवर्ती इकारः अच शब्देन उपास्य घटक उकार एव ग्राह्यः। गृह्यते चेत् अच भवति उपास्य घटक उकारः तदव्यवहित पूर्वत्व विशिष्टः इकपद बुद्ध्यः धकारोत्तरवर्ती इकारः अस्ति, अतः
तस्य स्थाने यणादेश प्राप्नोति। तर्हि तस्मिन् इति निर्दिष्टे पूर्वस्य अस्य परिभाषा शास्त्रस्य उपस्थितौ सत्याम् एकस्य धकारोत्तरवर्ती ईकारस्य स्थाने एव यणादेशः प्राप्यते इति कृत्वा अत्र व्यवस्था जाता। यत् इष्टं वर्तते तत् साधयितुं शक्यते, अतः अत्र व्यवस्था जाता। तर्हि पूर्वं तस्मिन् इति निर्दिष्टे पूर्वस्य इति शास्त्रस्य प्रवृत्तेः प्राक् अव्यवस्था आसीत्, प्रवृत्त्यनन्तरं व्यवस्था जाता इति कृत्वा अव्यवस्थायां व्यवस्था सम्पादकत्वात् तस्मिन् इति निर्दिष्टे पूर्वस्य अस्य शास्त्रस्य परिभाषा सूत्रत्वं वर्तते। नियम इत्युक्ते यदा किंचित् कार्यं केनचित् शास्त्रेण बोधितं तदेव कार्यं बोधयितुं यदि शास्त्रान्तरं प्रवृत्तं भवति तर्हि तत् शास्त्रं नियमशास्त्रम् इति कथ्यते। सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते। तर्हि यथा राजन्यस् पुरुषु इति समासस्य धातु भिन्न प्रत्यय भिन्न प्रत्ययान्त तदादि भिन्नार्थवत् शब्द स्वरूपत्वात् अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा प्राप्ता। तस्यैव प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे समास ग्रहणं कृतं। तत् समास ग्रहणं सिद्धे सति आरभमाणत्वात् प्रातिपदिक संज्ञायां सिद्धायां समासस्य प्रातिपदिक संज्ञा विधानार्थं कृत्तद्धित समासाश्च इति सूत्रे कृतं समास ग्रहणं नियमार्थं भवति। तर्हि सिद्धे सति आरभमाणो विधिः नियमाय कल्प्यते। एवमेव रोहसुपि रोहसुपि इति सूत्रस्य अर्थः रेफस्य विसर्गादेशः स्यात् सुपि। तर्हि छन्दस्सु पयस्सु छन्दर्सु पयर्सु इति स्थिते अत्र स्वादिस्व सर्वनाम स्थानेषु इति सूत्रेण छन्दर् इत्यस्य पदत्वात् पदस्य अन्तावयवः रेफः भवति। एवञ्च खरि अवसाने च परे पदान्तरेफस्य विसर्गः स्यात् इत्यर्थकेन खरवसानयोर् विसर्जनीयः इति शास्त्रेण अत्र रेफस्य स्थाने विसर्गादेशः प्राप्तः। तस्य रेफस्य स्थाने एव विसर्गादेश विधानाय रोहसुपि इति सूत्रम् आरब्धं। तत् सूत्रं नियमार्थं भवति। नियमस्य फलं तु भवन्तः जानन्त्येव। चतुर्थसु इत्यत्र विसर्गाभावः, कृत्तद्धित समासाश्च इति सूत्रघटक समासस्य नियमार्थत्व फलं वाक्यस्य प्रातिपदिक संज्ञा व्यावृत्तिः। अतः रोहसुपि कृत्तद्धित समासाश्च इत्यादि शास्त्राणि नियम शास्त्राणि कथ्यन्ते। तर्हि संज्ञा परिभाषा नियम विधि। विधि इत्युक्ते अपूर्व बोधकत्वं विधि सूत्रत्वं। यत् सूत्रम् अपूर्वं बोधयति तत् सूत्रं विधि सूत्रम् इति कथ्यते। यथा स्वौजस् इति सूत्रं वर्तते। तर्हि प्रातिपदिकात् स्वादयः प्रत्ययाः भवन्ति। अयम् अर्थः स्वौजस् इति सूत्रातिरिक्तेन केनचित् अन्येन शास्त्रेण न बोधितः। अतः अयम् अर्थः अपूर्वः। प्रातिपदिकात् स्वादयः भवन्ति, अयम् अर्थः अपूर्वः। तद्बोधयति, बोधं कारयति सुऔजस् इति सूत्रम्। अतः सुऔजस् इति सूत्रं विधि सूत्रम्। तर्हि अपूर्वबोधकत्वं विधिसूत्रत्वम्। अतिदेशः, अतिदेशो नाम वतिघटितत्वम् अतिदेशत्वम्। यत्र तेन तुल्यं क्रिया चेत् वतिः तत्र तस्यैव आभ्यां सूत्राभ्यां
विधीयमान वति प्रत्यय घटितत्वं यस्मिन् सूत्रे भवति तत् सूत्रम् अतिदेश सूत्रम् इति कथ्यते। यत्र यस्मिन् सूत्रे वत् इति भवति तत् सूत्रम् अतिदेश सूत्रम्। यथा स्थानिवदादेशो अनल विधौ स्थानिवत् स्थानिना तुल्यम् इति स्थानिवत् अत्र तेन तुल्यं क्रिया चेत् वतिः इति सूत्रेण वतिः विहितः। अतः वति घटितत्वं स्थानिवदादेशो अनल विधौ इति सूत्रे वर्तते। अतः स्थानिवदादेशो अनल विधौ इति सूत्रम् अतिदेश सूत्रं भवति। अधिकारो नाम उत्तरोत्तर संबंधः अधिकारः। यस्य सूत्रस्य अग्रतनेषु सूत्रेषु संबंधः भवति तत् सूत्रम् अधिकार सूत्रम् इति कथ्यते। यथा कारके अस्य सूत्रस्य कर्तुरीप्सिततमं कर्म साधकतमं कर्म करणं ध्रुवम् अपाये अपादानं कर्मणा यमभिप्रैति ससंप्रदानम् इत्यादिषु अग्रतन सूत्रेषु संबंधः भवति। अतः कारके इत्यधिकार सूत्रम्। एवमेव लस्य भस्य पदस्य अंगस्य इत्यादि सूत्राणि अपि अधिकार सूत्राणि। तर्हि एतादृश लक्षण लक्षितानि षड्विधानि सूत्राणि वर्तन्ते। तत्र अधिकार सूत्रम् अपि द्विविधं भवति। शुद्धाधिकार सूत्रम् उपसंक्रमिताधिकार सूत्रम्। एतत् विषयान्तरं वर्तते, अतः अन्यस्मिन् दिने कदाचित् बोधयिष्यामि। शुद्धाधिकार सूत्रम् इत्युक्ते यत्र यस्य सूत्रस्य केवलम् अधिकार एव भवति। कानिचित् तादृशानि अपि सूत्राणि वर्तन्ते यानि शास्त्राणि संज्ञाम् अपि संपादयन्ति एवञ्च उत्तरोत्तर सूत्रेषु अग्रतनेषु उत्तरोत्तर सूत्रेषु संबंधमपि कुर्वन्ति। यथा प्रत्ययः अयं विधिः अधिकारः अपि वर्तते संज्ञा अपि अस्ति। अतएव संज्ञा अधिकारोऽयम् इत्युक्ते यत्र यत्र अस्य संबंधः भवति तत्र तत्र प्रत्यय इति संज्ञा अपि भवति अधिकारः अपि। एवं च प्रत्ययः इदं सूत्रं संज्ञा प्रयुक्ताधिकार सूत्रम्। शुद्धाधिकारोऽपि भवति, केवलं पदस्य एव अधिकारः भवति। यथा उत्तरपदाधिकारः। उत्तरपद इति कस्यचित् संज्ञा नास्ति। केनचित् यथा अंगसंज्ञा विधीयते, भसंज्ञा विधीयते, तद्वत् उत्तरपद संज्ञा केनचित् शास्त्रेण न विधीयते। समर्थानां प्रथमादवा अस्य अधिकारः भवति, समर्थानाम् इत्यस्य अधिकारः। तर्हि अयं शुद्धाधिकारः वर्तते। समर्थ इति संज्ञा विधायकं किंचित् शास्त्रं नोपलभ्यते, अतः तस्य शुद्धाधिकारत्वं। किन्तु प्रत्यय इत्यस्य अंग इत्यस्य भ इत्यस्य संज्ञा प्रयुक्ताधिकारत्वेन उपसंक्रमिताधिकारत्वम् इति अधिकारभेदः अस्ति। तत् कदाचित् अग्रे बोधयिष्यामि। तर्हि एतादृशं षड्विध लक्षण लक्षितं सूत्रस्वरूपम् अष्टाध्याय्याम् उपलभ्यन्ते। तर्हि अ इ उण इत्यादीनि चतुर्दशानि सूत्राणि वर्तन्ते। तर्हि एतेषां सूत्राणां षड्विधेषु सूत्रेषु कुत्रान्तर्भावः इति प्रश्नः। संज्ञासूत्रेषु अंतर्भावः वक्तुं न शक्यते, यतोहि यथा वृद्धिरादय च अदेङ्गुणः इत्यादि सूत्रैः शक्तिग्रहः कार्यते, तद्वत् अ इ उण इत्यादि शास्त्रैः शक्तिग्रहः न कार्यते। अतः शक्तिग्राहकत्वाभावात् वृत्तिपरिच्छेदकत्वाभावात्
अ इ उण इत्यादीनां संज्ञासूत्रत्वं न वर्तते। अनियमे नियमकारित्वाभावात् परिभाषासूत्रत्वं नास्ति। अपूर्वबोधकत्वात् विधिसूत्रत्वं न वर्तते। सिद्धे सति आरभमाण विधायकत्वाभावात् नियमसूत्रत्वं नास्ति। उत्तरोत्तर संबंधाभावात् अधिकार सूत्रत्वं न वर्तते। वति घटितत्वाभावात् अतिदेश सूत्रत्वं नास्ति। अतः इमानि सूत्राणि कुत्रान्तर्भवन्ति इति प्रश्नः। अस्य प्रश्नस्य समाधानाय नागेशभट्टैः उच्यते यत् येषां क्रमबोधकत्वेपि आदिरन्तेन इत्यनेन एकवाक्यतया वृत्तिपरिच्छेदकत्वेन संज्ञासूत्रत्वम्। अर्थात् अ इ उण इत्यादि शास्त्राणां संज्ञासूत्रत्वमेव अस्ति। तर्हि प्रश्नः, अधुना शक्तिग्राहकत्वाभावात् वृत्तिपरिच्छेदकत्वाभावात् वा एतेषां कथं संज्ञासूत्रत्वं? तर्हि उच्यते अ इ उण इत्यादि सूत्राणि क्रमबोधकानि वर्तन्ते। क्रम इत्युक्ते वर्णसमाम्नाये पूर्वम् अकारः पठितः, अकारः उपदिष्टः, तदनन्तरम् इकारः उपदिष्टः, तदनन्तरम् उकारः उपदिष्टः। तर्हि इमानि क्रमबोधकानि केवलम् अ इ उण इत्यादि शास्त्राणि वर्णान् नैव बोधयन्ति, अपितु क्रमविशिष्टान् वर्णान् बोधयन्ति। तर्हि अ इ उण इत्यादि शास्त्राणां क्रमबोधकत्वम् अस्ति। क्रमबोधकत्वेपि तस्य संज्ञासूत्रत्वं कथं? तर्हि प्रत्याहार संज्ञा विधायकं सूत्रं वर्तते आदिरन्तेन सहेता इति सूत्रम्। अनेन सूत्रेण प्रत्याहाराः निर्मीयन्ते। तर्हि प्रत्याहार निर्माणं कुत्र स्यात्? वर्णसमाम्नाये एव। वर्णसमाम्नायम् अन्तरेण अनादि प्रत्याहाराणां निर्माणं नैव संभवति। अच प्रत्याहारः निर्मातव्यः। तर्हि आदिरन्तेन सहेता इति सूत्रस्य कुत्र प्रवृत्तिः कार्या? अ इ उण इत्यादि 14 सूत्रेष्वेव। अतः आदिरन्तेन सहेता इति शास्त्रस्य अ इ उण इत्यादि शास्त्रेण सह एकवाक्यता भवति। एकवाक्यता नाम वाक्यैकवाक्यता। तत् अधुना इदानीम् अनुपदमेव वक्ष्यामि। तर्हि एकवाक्यता भवति। एकवाक्यतायां सत्यामेव आदिरन्तेन सहेता इति सूत्रेण अजादयः प्रत्याहाराः साध्यन्ते। तर्हि स्वातन्त्र्येण अजादि संज्ञाम् आदिरन्तेन सहेता इति सूत्रं न करोति, अपितु अ इ उण इत्यादि शास्त्राणां सहाय्येनैव अजादि संज्ञां करोति। अतः यथा आदिरन्तेन सहेता इति सूत्रस्य शक्तिग्राहकत्वात् संज्ञासूत्रत्वं, तदवत् अ इ उण इत्यादि शास्त्राणामपि शक्तिग्राहकत्वात् वृत्तिपरिच्छेदकत्वाद् वा संज्ञासूत्रत्वम् इति पंक्त्यर्थः। इदानीं पश्यन्तु, एकवाक्यता त्रिविधाः भवन्ति। पदैकवाक्यता, वाक्यैकवाक्यता, अर्थैकवाक्यता च। पदैकवाक्यता नाम
निरूप्य निरूपक भावापन्न बोध प्रयोजकत्वं पदैक वाक्यत्वम्। वाक्यैक वाक्यता नाम उपजीव्य उपजीवक भावापन्न विषयता प्रयोजक बोधजनकत्वं वाक्यैक वाक्यत्वं। तर्हि आदिरन्तेन सहेता इति शास्त्रेण तस्य अन्यत्र एकत्र उदाहरणं प्रदर्शयामि। यथा तस्मिन्निति निर्दिष्टे पूर्वस्य अनेन शास्त्रेण निर्दिष्टे पूर्वस्य इति पदद्वयम् उपस्थापितम् इको यणचीति सूत्रे। तर्हि निर्दिष्टे इत्यस्य अचीति पदेन सह अन्वयः पूर्वस्य इति षष्ठ्यन्तस्य इकः इति षष्ठ्यन्तेन सह अन्वयः। तर्हि तत्र पदस्य पदेन सह संबंधः अस्ति, अतः अत्र पदैक वाक्यता वर्तते। क्वचित् वाक्यार्थस्य वाक्यार्थेन सह संबंधः भवति, तत्र वाक्यैक वाक्यता। यथा सार्वधातुकार्धधातुकयोः इति सूत्रं वर्तते। अस्य सूत्रस्य अर्थः इगन्ताङ्गस्य गुणः स्यात् सार्वधातुकार्धधातुकयोः परयोः। गुणवृद्धिनिषेध सूत्रं वर्तते किङिति च। तस्य सूत्रस्य अर्थः कितिङिति प्रत्यये परतः इगलक्षणे गुणवृद्धि न स्तः। तर्हि किङिति च इति सूत्रेण गुणवृद्ध्योः निषेधः क्रियते। निषेधः इत्युक्ते अभावः बोध्यते। तर्हि अभावज्ञानं प्रति प्रतियोगि ज्ञानं कारणं भवति। यावत् प्रतियोगि ज्ञानं न स्यात् तावत् अभावज्ञानं भवितुं नार्हति। अभावज्ञानार्थं प्रतियोगिनः प्रसिद्धिः अपेक्षते। अप्रसिद्ध प्रतियोगिकः अभावः नैयायिकैः नैव अङ्गीक्रियते। यस्याभावस्य प्रतियोगी अप्रसिद्धः तादृशः अभावः नैव अङ्गीक्रियते। यथा पश्यन्तु बन्ध्यासुताभावः। बन्ध्यासुताभावस्य प्रतियोगी बन्ध्यासुतः वर्तते, स अप्रसिद्धः एव। काञ्चनमय पर्वताभावः। काञ्चनमय पर्वताभावस्य प्रतियोगी काञ्चनमय पर्वतः, स अप्रसिद्धः। गगनारविन्दाभावः। गगनारविन्दाभावस्य प्रतियोगी गगनारविन्दम्। गगनारविन्दम् अप्रसिद्धमेव अस्ति, अतः अप्रसिद्ध प्रतियोगिकः अभावः नैव अङ्गीक्रियते। एतद् अभिप्रेत्यैव प्राप्तौ सत्यां निषेधः इति वैयाकरणैः उच्यते। प्रसक्तमेव प्रतिषिध्यते नाप्रसक्तं। यदि किंचित् वस्तु प्रसक्तं वर्तते तस्यैव प्रतिषेधः युज्यते, अप्रसक्तस्य प्रतिषेधः नैव युज्यते। पश्यन्तु, भवन्तः भोजनं कुर्वन्ति, कश्चन आगत्य तस्य हस्ते दधि न वर्तते, स रिक्तहस्तः आगतः। भोजन काले भवन्तः यदि तं पुरुषम् उद्दिश्य कथयन्ति दधि न ददातु, दधि न ददातु, स तर्हि जनाः किं चिन्तयिष्यन्ति? मेंटल प्रॉब्लम अस्ति, मानसिकी समस्या अस्ति। यतोहि स तु यः परिवेष्टा वर्तते स दधि न परिवेशयति, तथापि अयं निषेधति। अतः यदा दधि न प्रसक्तं तस्य यदि निषेधः बोध्यते
तर्हि स निषेधः न युज्यते। तर्हि किन्तु यदा दधि प्रसक्तं परिवेष्टा दधि परिवेशयति तस्य यदि प्रतिषेधः उच्यते, अधुना दधि मास्तु मास्तु तदानीं तु युज्यते। अतः प्रसक्तम एव प्रतिषिध्यते, अप्रसक्तम न प्रतिषिध्यते। तर्हि यदि कितनित प्रत्यये परतः गुणवृद्धि प्रसक्ते अस्तः तदानीं तस्य तु प्रतिषेधः युज्यते। यदि वृद्ध्योः प्राप्तिः नास्ति तदानीं प्रतिषेधः न युज्यते। यथा भूतम् इत्यत्र अथवा भूतवान् इत्यत्र पश्यन्तु, भूधातोः अक्तप्रत्यये कृते अक्तप्रत्ययस्य आर्धातुकत्वात् अत्र सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः प्राप्तः, तस्य निषेधः किङति च इति सूत्रेण भवति। कित् प्रत्ययः वर्तते अक्तप्रत्ययः, तस्मिन् परतः इगन्ताङ्गस्य भू इत्यस्य स्थाने गुणः प्रसक्तः, तस्य निषेधः भवति। तर्हि किङति च इति सूत्रेण गुणवृद्ध्योः निषेधः बोध्यते। निषेधज्ञानं प्रति, निषेध इत्युक्ते अभावः, अभावज्ञानं प्रति प्रतियोगिज्ञानं कारणं भवति। तर्हि निषेधः प्रतियोगिनम् आकाङ्क्षते। अतः प्रतियोगी समर्पणाय किङति च इति सूत्रेण सह सार्वधातुकार्धातुकयोः इति सूत्रस्य एकवाक्यता जायते। इयञ्च एकवाक्यता वाक्यैकवाक्यता भवति। निषेधस्य निषेध्याकाङ्क्षा वर्तते, अतः निषेध्याकाङ्क्षा पूरणार्थं किङति च इति सूत्रे सार्वधातुकार्धातुकयोः इति सूत्रम् उपतिष्ठते। तेन अधुना सार्वधातुकार्धातुकसंज्ञक कित गित नित प्रत्यये परतः इगन्ताङ्गस्य स्थाने गुणवृद्धि न स्तः इति किङति च इति सूत्रस्य निष्कृष्टः अर्थबोधः जायते। तर्हि अत्र पश्यन्तु, सार्वधातुकार्धातुकयोः इगन्ताङ्गस्य गुणः स्यात् सार्वधातुकार्धातुकयोः अस्य वाक्यार्थस्यैव किङति च इति सूत्रेण जायमानेन, किङति च इति सूत्रेण यः जायमानः अर्थः वर्तते तेन अर्थेन सह सम्बन्धः जातः। तर्हि अत्र वाक्यैकवाक्यता, तर्हि उपजीव्य उपजीवक भावापन्न विषयता प्रयोजकत्वं वर्तते सार्वधातुकार्धातुकयोः इत्यत्र किङति च इत्यत्र च। उपजीव्य इत्युक्ते कारणम्, उपजीवक इत्युक्ते कार्यं। तर्हि कार्यं वर्तते गुणवृद्धिनिषेधः, तस्य उपजीव्यं भवति सार्वधातुकार्धातुकयोः। तर्हि अत्र उपजीव्य उपजीवक भावापन्न बोध प्रयोजकत्वं सार्वधातुकार्धातुकयोः इत्यत्र किङति च इत्यत्र च वर्तते। अतः अत्र वाक्यैकवाक्यता भवति। अत्र प्रकृतस्थलेपि आदिरन्तेन सहेता इति सूत्रेण या प्रत्याहार संज्ञा क्रियते तां संज्ञां प्रति कारणं भवति अ इ उण इत्यादि शास्त्राणि। अ इ उण इत्यादि शास्त्राणि न स्युः तर्हि अजादि संज्ञा नैव भवितुमर्हति। अतः आदिरन्तेन सहेता इत्येतत् सूत्रजन्य शाब्दबोधं प्रति अथवा आदिरन्तेन सहेता इति सूत्रेण विधीयमानाम् अजादि संज्ञां प्रति कारणं भवति अ इ उण इत्यादि शास्त्रम्। तर्हि कारणम् इत्युक्ते उपजीव्यम्, कार्यम् इत्युक्ते उपजीवकम्,
तर्हि उपजीव्योपजीवक भावापन्न विषयता प्रयोजकत्वम् अत्र अ इ उण आदिरन्तेन सहेता इत्यनयोः शास्त्रयोः वर्तते। अतः अत्र वाक्यैकवाक्यता भवति। तर्हि आदिरन्तेन सहेता इति शास्त्रस्य अ इ उण इत्यादि शास्त्रैः सह वाक्यैकवाक्यता जाता। वाक्यैकवाक्यतायां सत्यामेव अजादि संज्ञानां सिद्धिः भवति। अजादि पदस्य शक्तिग्रहः भवति। अच् प्रत्याहारः अकारादि चान्त समुदाय घटक वर्णेषु शक्तः। अच प्रत्याहारः अजादि चान्त समुदाय घटक वर्णेषु शक्तः। तर्हि अकारादि चान्त समुदाय घटक अकारादि चान्त समुदायः कुत्र लब्धुं शक्यते? वर्णसमाम्नाये एव। अतः तत्रैव शक्तिग्रहं कारयति अजादि शब्दानाम् इति कृत्वा शक्तिग्राहकत्वं यथा आदिरन्तेन सहेता इति सूत्रस्य वर्तते तद्वत् अ इ उण इत्यादि शास्त्राणामपि अस्ति। अतः अ इ उण इत्यादि शास्त्राणां साक्षात् वृत्तिपरिच्छेदकत्वाभावेपि आदिरन्तेन सहेता इत्येतत् शास्त्रैकवाक्यतापन्नस्य अ इ उण इत्यादि शास्त्रस्य वृत्तिपरिच्छेदकत्वम् अस्त्येव। अतः वृत्तिपरिच्छेदकत्वात् संज्ञासूत्रत्वं भवति। अथ च अ इ उण इत्यादि शास्त्राणि क्रमबोधकानि सन्ति। क्रमाणां कदा उपयोगः? संज्ञाद्वारैव क्रमाणाम् उपयोगः। यदि अजादि संज्ञाः क्रियन्ते तदा एव क्रमस्य उपयोगः। संज्ञा न क्रियते चेत् अधुना क्रमस्य नास्ति कश्चन उपयोगः। अतः क्रमद्वारैव संज्ञाद्वारैव क्रमस्य उपयोगः वर्तते। संज्ञा संपादनाय च शक्ति बोधनाय च आदिरन्तेन सहेता इति शास्त्रस्य अ इ उण इत्यादि शास्त्रेण सह वाक्यैकवाक्यता आवश्यम अंगीकर्तव्या। अतः वाक्यैकवाक्यतापन्नस्य आदिरन्तेन सहेता इत्येतत् शास्त्रैकवाक्यतापन्नस्य अ इ उण इत्यादि शास्त्रस्य वृत्ति परिच्छेदकत्वात्, वृत्ति इत्युक्ते शक्ति, शक्ति परिच्छेदकत्वात् शक्तिबोधकत्वात् संज्ञासूत्रत्वं वर्तते। अधुना प्रश्नः यत् आदिरन्तेन सहेता इति सूत्रेण अजादि संज्ञा एव कर्तुं न शक्यते। कथम्? आदिरन्तेन सहेता इति सूत्रस्य कः अर्थः? कश्चन वदति आदिरन्तेन सहेता इति सूत्रस्य कः अर्थः सिद्धान्तकौमुद्यां कृतः? अन्त्येन इता सहितः आदिः मध्यगानं स्वस्य च संज्ञा। हाँ, अन्त्येन इता सह आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अर्थात अन्त्य इत संज्ञक वर्णेन सह उच्चार्यमाणः आदिः मध्यगानां स्वस्य च संज्ञा स्यात्। अयम् अर्थः स्वीकृतः। अधुना अच प्रत्याहारः निर्मातव्यः वर्तते। तर्हि पूर्वम् अस्माभिः कथं चिन्त्यते स्म? अन्त्य इत संज्ञकः वर्णः वर्तते अयौच् सूत्रघटक चकारः, तेन सह उच्चार्यमाणः आदिः अस्ति अच्। अतः अयम् अच् मध्यगानाम् इकारादीनाम् एवं च स्वस्य अकारस्य च बोधकः भवति। एवं अस्माभिः चिन्त्यते स्म। किन्तु इदानीम् एतादृशार्थ स्वीकारे अच प्रत्याहारस्य सिद्धिः कर्तुं न शक्यते। यतोहि अच प्रत्याहारः निर्मातव्यः वर्तते। तर्हि
आदि भवति अ इ उण इति सूत्र घटकः अकारः, अन्त्य इत संज्ञक वर्णः भवति ऐ औच् इत्यत्र चकारः, तर्हि अन्त्य इत संज्ञक वर्णः ऐ औच् सूत्र घटक चकारः, तेन सह अर्थात अन्त्य इत संज्ञक वर्णेन सह उच्चार्यमाणः आदिः अकारः नास्ति। ऐ औच् सूत्र घटक चकारः अन्त्य इत संज्ञकः वर्णः, तेन सह उच्चार्यमाणः वर्णः वर्तते ऐकारः औकारः, अकारः नास्ति। तर्हि अन्त्य इत संज्ञक वर्णेन सह आदि वर्णस्य उच्चार्यमाणत्वाभावात् अजादि संज्ञा एव न स्यात्। यत्र तु चकारेण सह अकारः उच्चार्यमाणः वर्तते, यथा ऊकालः अच् ह्रस्व दीर्घ प्लुतः, संधि विच्छेदं कृत्वा वदामि, उकालो झ्रस्व दीर्घ प्लुतः, अत्र ऊकालः अच् ह्रस्व दीर्घ प्लुतः, तर्हि अच् इत्यत्र चकारः अस्ति, तेन सह उच्चार्यमाणः आदिः अकारः वर्तते, किन्तु अच् घटक चकारः न इत्संज्ञकः, फलाभावात् तत्र इत्संज्ञायाः किमपि फलं न वर्तते। अतः फलाभावात् यत्र चकारेण सह अकारः उच्चार्यमाणः अस्ति तत्र चकारः इत्संज्ञकः नास्ति फलाभावात्। यत्र तु ऐ औच् सूत्र घटक चकारः इत्संज्ञकः वर्तते तत्र अन्त्य इत्संज्ञक वर्णेन सह अकारः उच्चार्यमाणः नास्ति। अतः अजादि संज्ञा एव न स्यात्। एवमेव अनादि संज्ञा विषयेपि एवमेव शंका। तर्हि किं कर्तव्यं? तर्हि नागेश भट्टैः उच्यते यत् सूत्रे अन्त्य इत शब्दस्य अन्त्य इत सदृशे लक्षणा, आदि शब्दस्य आदि सदृशे लक्षणा। आदिरन्तेन सहेता इति सूत्र घटक अन्त्य इत शब्दस्य अन्त्य इत सदृशे लक्षणा, आदि शब्दस्य आदि सदृशे लक्षणा। तर्हि लक्षणायां सत्याम् अन्त्य इत सदृशेन सह उच्चार्यमाणः यः आदि सदृशः स मध्यगानां स्वस्य च संज्ञा स्यात्। अयं सूत्रार्थः लभ्यते। तर्हि अधुना अन्त्य इत संज्ञकः वर्णः वर्तते ऐ औच् इत्यत्र चकारः, तत्सदृशः वर्णः अच घटक चकारः अस्ति न वा? सादृश्यञ्च स्ववृत्ति धर्मवत्वेन स्वम् ऐ औच् सूत्र घटक चकारः तद्वृत्ति धर्मः चत्वरूपो धर्मः, तादृश धर्मवत्वम् अच् उकालो झ्रस्व दीर्घ प्लुतः इति सूत्र घटक अच शब्द घटक चकारे चत्वरूपः धर्मः अस्ति न वा? अस्ति। अतः अन्त्य इत संज्ञक वर्णः ऐ औच् सूत्र घटक चकारः, तत्सदृशो वर्णः अच घटक चकारः, एवंच आदि वर्णः अ इ उण सूत्र घटक अकारः, तत्सदृशः वर्णः अच घटक अकारः। उभयत्रापि सादृश्यं स्ववृत्ति धर्मवत्वेन। तर्हि अन्त्य इत सदृशेन सह उच्चार्यमाणः यः आदि सदृशः अच् स आद्यन्ताक्षिप्त समुदाय घटक वर्णस्य बोधकः।
तर्हि आद्यन्ताक्षिप्त समुदायः अकारादि चान्त समुदायः तद घटक वर्णाः भवन्ति अकारादयः तेषां वर्णानाम् अच शब्दः बोधको भवति। तर्हि निष्कर्षः कः जातः आदिरन्तेन सहेता इति सूत्रे अन्त्य इत शब्दः अन्त्य इत सदृश बोधकः आदि शब्दः आदि सदृश बोधकः अयं निष्कर्षः जातः। अधुना इतोपि छात्राणां सौकर्याय एवं अस्माभिः बोधितं, किन्तु निष्कृष्टः अर्थः आदिरन्तेन सहेता इति सूत्रस्य कः जायते तर्हि एवं वक्तव्यम् अन्त्य इत सदृश सहितः यः आदि सदृशः तद घटितं पदं स्वविशिष्टानां संज्ञा स्यात्। अन्त्य इत सदृश सहितः यः आदि सदृशः तद घटितं पदं स्वविशिष्ट वर्णानां संज्ञा स्यात्। वैशिष्ट्यञ्च स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठाद्यवयवता निरूपक समुदाय घटकत्व स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतावयवता निरूपक समुदाय घटकत्व इत्युभय संबंधेन। अधुना समन्वयः कर्तव्यः। अन्त्य इत शब्दस्य कुत्र लक्षणा स्वीकृता अन्त्य इत सदृश वर्णे, तर्हि यस्य सादृश्यं स प्रतियोगी यत्र सादृश्यं स अनियोगी। तर्हि अधुना अच प्रत्याहारः निर्मातव्यः वर्तते। तर्हि अन्त्य इत वर्णः भवति ऐ औच् इत्यत्र चकारः, तत्सदृशः वर्णः भवति अच इत्यत्र चकारः। तर्हि कस्य सादृश्यं कुत्र बोध्यते ऐ औच् सूत्र घटक अन्त्य इत संज्ञक चकार सादृश्यम अच शब्द घटक चकारे बुध्यते। तर्हि यस्य सादृश्यं स प्रतियोगी यत्र सादृश्यं स अनियोगी। तर्हि अन्त्य इत संज्ञक वर्ण सादृश्यम अच घटक चकारे बुध्यते। तर्हि सादृश्यस्य अनियोगी भवति अच घटक चकारः, प्रतियोगी भवति ऐ औच् सूत्र घटक चकारः। एवमेव आदि शब्दस्य आदि सदृशे लक्षणा कृता। तर्हि सादृश्यस्य प्रतियोगी भवति अ इ उण सूत्र घटक अकारः, अनियोगी भवति अच घटक अकारः। तर्हि अधुना अच प्रत्याहारः निर्मातव्यः। तर्हि सादृश्य प्रतियोगित्वेन कः वर्णः विवक्षितः राहुल जी? अवर्णः विवक्षितः। एवंच ऐ औच् इत्यत्र चकारः विवक्षितः। यदि अन्त्य इत सादृश्यं गृह्यते तर्हि अन्त्य इत सादृश्यस्य प्रतियोगी भवति अन्त्य इत संज्ञक वर्णः। आदि सादृश्यं यदि ग्राह्यं चेत् आदि सादृश्यस्य प्रतियोगी भवति आदिः अकारः अच प्रत्याहार निर्माण काले। तर्हि अत्र एकत्र समन्वयं कुर्मः। अन्त्य इत सदृश सहितः यः आदि सदृशः तद घटितं पदं स्वविशिष्टानां संज्ञा स्यात्। तर्हि स्वपदेन अच इति ग्राह्यं
यः प्रत्याहारः निर्मातव्यः स प्रत्याहारः स्वपदेन ग्राह्यः। तर्हि अच् प्रत्याहारः निर्मातव्यः वर्तते, तर्हि स्वपदेन अच् प्रत्याहारः गृह्यते। स्ववैशिष्ट्यम् अकारादि चान्त समुदाय घटक प्रत्येकं वर्णेषु बोध्यं वर्तते उभाभ्यां संबंधाभ्यां। तर्हि प्रथमः संबंधः वर्तते स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्व। प्रथमः संबंधः पश्यन्तु, स्वम् अच् स्वघटक वर्णः अकारः स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णः अ इ उण इत्यत्र अकारः तन्निष्ठ आद्यवयवता निरूपकः समुदायः अकारादि चान्त समुदायः तदघटकत्वम् अ इ उ रि लृ ए ओ ऐ औ इत्यत्र अस्ति न वा? अस्ति। एवमेव द्वितीयः संबन्धः स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतावयवता निरूपक समुदाय घटकत्व। तर्हि स्वं पुनः अच् स्वघटकः वर्णः चकारः तन्निष्ठ अनियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षितः वर्णः ऐ औच् इत्यत्र चकारः तन्निष्ठ अंतावयवता निरूपकः समुदायः अकारादि चान्त समुदायः तादृश समुदाय घटकत्वं प्रत्येकं वर्णेषु अकारादिषु वर्तते। अतः अच् वैशिष्ट्यं अकारादि चान्त समुदाय घटक प्रत्येकं वर्णेषु समागतम्। तर्हि अन्त्य इत सदृशेन सह उच्चार्यमाणः आदि सदृशः भवति अच् तद विशिष्टः वर्णः भवति अकारादि चान्त समुदाय घटक प्रत्येकं वर्णः तस्य संज्ञा अच् भवति। वैशिष्ट्यं पुनः एकवारं वदामि, भवन्तः लिखन्तु। वैशिष्ट्यं च स्वघटक वर्णनिष्ठ अनियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्व। प्रथमः संबंधः। द्वितीयः स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतावयवता निरूपक समुदाय घटकत्व। एतदुभय संबंधेन इदानीम् आदिरन्तेन सहेता इति सूत्रेण अजादि संज्ञा कर्तुं शक्यते। एतदभिप्रायेण नागेशभट्टैः अत्र लिखितम्। एकवाक्यता च आदि अकारादि अन्ते नेता तत्सदृशेन णकारादिना सह उच्चार्यमाण आद्यन्ताक्षिप्तानां संज्ञा इति। यदा आदि शब्दस्य आदि सदृशे अन्त्य शब्दस्य अन्त्य सदृशे लक्षणा क्रियते तदा अणादि संज्ञा कर्तुं शक्यते। अणादि अण प्रत्याहारः निर्मातव्यश्चेत् अण प्रत्याहारः द्विधा निर्मातुं शक्यते। अ इ उण सूत्र घटकणकारेण एवं लण सूत्र घटकणकारेण। अ इ उण सूत्र घटकणकारेण निर्मातव्यः पूर्वणकारेण चेत् अन्त इत् संज्ञकः वर्णः भवति अ इ उण सूत्र घटकणकारः तत्सदृशः
वर्णः भवति अणोऽप्रगृह्यस्यानुनासिकः इति सूत्रघटक अणघटकणकारः। आदिः भवति अ इ उण् इत्यत्र अकारः, तत्सदृशः वर्णः भवति अणोऽप्रगृह्यस्यानुनासिकः इति सूत्रघटक अणघटक अकारः। तर्हि अन्त्य इत सदृशेन सह उच्चार्यमाणः आदिसदृशः भवति अणोऽप्रगृह्यस्यानुनासिकः इति सूत्रघटकः अण स तद् विशिष्टः वर्णः भवति अकारादिणान्त समुदाय घटक वर्णः अ इ उ। वैशिष्ट्यञ्च स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्व स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठान्तावयवता निरूपक समुदाय घटकत्व एतदुभय संबंधेन। पश्यन्तु स्वम् अण तद घटकम अ तन्निष्ठानियोगिता अस्ति खलु। अधुना अकार अ इ उण् सूत्र घटक अकार सादृश्यम अण घटक अकारे बोधितं, तर्हि अकार सादृश्यस्य आनियोगी भवति अण घटक अकारः। तर्हि स्वम् अण तद घटकः अकारः तन्निष्ठानियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षितः वर्णः अ इ उण् इत्यत्र अकारः तन्निष्ठ आद्यवयवता निरूपकः समुदायः अकारादिणान्त समुदायः तद घटकः वर्णः भवति अ इ उ। तद घटकत्वं त्रिषु वर्णेषु आगतम् इति प्रथम संबंधेन अणवैशिष्ट्यं प्रत्येकम् अ इ उ इत्येतेषु वर्णेषु आगतम्। द्वितीयः संबंधः वर्तते स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठान्तावयवता निरूपक समुदाय घटकत्व। स्वम् अण तद घटकः वर्णः अणकारः तन्निष्ठा नियोगिता वर्तते, यतोहि अ इ उण् सूत्र घटक अन्त्य इतणकार सादृश्यम् अण घटक अणकारे यदि बोध्यते तर्हि अन्त्य इतणकार सादृश्यानि योगिता अण घटक अणकारे आगता। अतः स्वम् अण तद घटकः अणकारः तन्निष्ठानि योगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षितः वर्णः अ इ उण् इत्यत्र अणकारः तन्निष्ठ अन्तावयवता निरूपकः समुदायः अकारादिणान्त समुदायः तद घटकत्वं प्रत्येकं वर्णेषु वर्तते इति कृत्वा उभाभ्यां संबंधाभ्याम् अणवैशिष्ट्यम् अका अ इ उ इति त्रिषु वर्णेषु आगतम्। अतः त्रयाणां वर्णानाम् अण प्रत्याहारः बोधकः भवति। यदि पूर्वणकार निष्पन्नः अण प्रत्याहारः गृह्यते चेत्, यदि लणसूत्र घटक अणकार निष्पन्नः अण प्रत्याहारः बोध्यते तर्हि पूर्वोक्तरीत्या सर्वेषु वर्णेषु अण शब्द वैशिष्ट्यं ग्राह्यम् अकारादि परणान्त समुदाय घटक वर्णानां बोधकः परणकार निष्पन्नः अण प्रत्याहारः भवति। तर्हि अद्य अत्रैव विरमामि, पुनः श्वः वक्ष्यामि। यदि छात्राणां प्रश्नः अस्ति चेत् वदन्तु। कालः जातः वर्तते, प्रतिदिनं मया अधिकः कालः भवतां नीयते, तदर्थं क्षमां याचे। यतोहि एकवारं भवति चेत् अधिकसमये नाम क्लेशः न जायते महोदय। प्रश्नः अस्ति चेत् वदन्तु। आं महोदय। महोदय, भवद्भिः उक्तं चेत् अधिकारसूत्रं द्विविधमस्ति। तत् एकमस्ति शुद्धाधिकारः सूत्रं, किञ्च अपरं किमस्ति महोदय? तत् एकम् उपसंक्रमिताधिकारः। उपसंक्रमिताधिकारः यथा प्रत्ययः अंगस्य भस्य संज्ञा प्रयुक्तो अधिकारः,
आं महोदय। महोदय पुनः एकं लक्षणम् अपेक्षते, नाम विधिसूत्रस्य लक्षणं किम् उक्तं भवद्भिः तत् मया न श्रुतुम् अपारे। अपूर्वबोधकत्वं विधिसूत्रत्वम्, अपूर्वबोधकत्वं विधिसूत्रत्वम्। अन्येषां प्रश्नाः सन्ति? महोदय आदिरन्तेन सहायता इति सूत्रस्य निकृष्टं लक्षणं किमासीत्? हाँ, अन्त्य इत सदृशेन सह उच्चार्यमाणः यः आदिसदृशः स स्वविशिष्टानां संज्ञा वैशिष्ट्यञ्च स्वघटक वर्णनिष्ठा नियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ आद्यवयवता निरूपक समुदाय घटकत्व स्वघटक वर्णनिष्ठ अनियोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंतावयवता निरूपक समुदाय घटकत्व एतद् उभय संबंधेन। गुरुजी प्रणाम, एक प्रश्न है। हाँ जी जी बोले। गुरुजी वृद्धिरादैच इति सूत्रं यथा शक्ति नियामकं भवति तत्र आदैच निरूपित शक्तिं बोधयति खलु। हाँ सत्यं सत्यं। अणादीनां यदि संज्ञासूत्रत्वं तर्हि अत्र शक्तिबोधकत्वं कथं भवति इति। यतोहि अण शब्देन यथा वृद्धि शब्दस्य आदैच रूपे अर्थे शक्ति वृद्धिरादैच इति सूत्रं बोधयति, तद्वत् अण शब्दस्य शक्तिं बोधयति आदिरन्तेन सहेता इति सूत्रं। कुत्र अकारादिणान्त समुदाय घटक प्रत्येकं वर्णेषु। तर्हि वृद्धि शब्दस्य कः अर्थः? आदैच रूपः अर्थः। वदन्तु, वृद्धि शब्दस्य कः अर्थः? आदैच रूपः अर्थः। तर्हि अण शब्दस्य कः अर्थः? अकारादि चान्त समुदाय घटक प्रत्येकं वर्णः अर्थः। वदन्तु, अकारादि चान्त समुदाय। शनैः शनैः वदन्तु, अण शब्दस्य कुत्र शक्तिः? अकारादि अणान्त समुदाय घटक प्रत्येकम् अकारादिषु वर्णेषु शक्तिः। आम्। तर्हि अण शब्दस्य कुत्र शक्तिः? अकारादि अणान्त समुदाय घटक अकारादि वर्णेषु शक्तिः। न, अकारादि अणान्त समुदाय घटक प्रत्येकं वर्णेषु शक्तिः। पुनः वदन्तु, अकारादि अणान्त समुदाय घटक प्रत्येकं वर्णेषु शक्तिः। हाँ, अच शब्दस्य कुत्र शक्तिः? अकारादि चान्त समुदाय घटक प्रत्येकं वर्णेषु। खर शब्दस्य कुत्र शक्तिः? खकारादि रान्त समुदाय घटित घटक प्रत्येकं वर्णेषु। साधु साधु। तर्हि महोदय यदा एकवाक्यता भवति तदानीमेव एवं भवति खलु। अधुना अकारादि णान्त समुदायः कुत्र उपलभ्येत? वर्ण समाम्नाये एव खलु। आम्। समुदाय इत्युक्ते ग्रुप। अ इ उ ऋ ऋ ए ओ ऐ औ ह य व र ल अयमेव अकारादीनां समुदायः खलु। अयं समुदायः वर्ण समानानायम् अतिरिच्य कुत्र उपलभ्यते? तर्हि यथा नाम सुपः इत्यादौ सुप्रत्याहारेषु अपि एवं तत्सदृशे लक्षणं कर्तव्यं वा? तत् श्वः वक्ष्यामि। अधुना सविचारः अवशिष्टः, अग्रे एव आगच्छति। अद्य कालः अधिकः जातः इति कृत्वा सविचारः नोपस्थापितः। श्वः वक्ष्यामि। ठीक है गुरुजी, प्रणाम। गुरुजी, हाँ प्रश्न था। गुरुजी मतलब संज्ञा सूत्र तुम साक्षात् वृत्ति परिच्छेदकत्व अभावे अपि अयं सूत्रस्य आदिरन्तेन सहेत इति सूत्र सहकृत एव साक्षात् शक्ति परिच्छेदकत्वम् अस्ति इति कारणात् तस्य संज्ञा सूत्रत्वम्। सत्यं सत्यं।
नाम साक्षात् वृत्तिबोधकत्व वृत्तिपरिच्छेदकत्वं नास्ति। नास्ति अपितु आदिरन्तेन तिरन्तेन सहेता इत्येतत् सूत्रेण वाक्यैकवाक्यतापन्नत्वेन एवं वृत्तिपरिच्छेदकत्वात् संज्ञासूत्रत्वम्। साक्षात् नास्ति परन्तु साक्षात् नास्ति। वाक्यैकवाक्य वाक्यैकवाक्यता यदा भवति तदा एव तस्य तदा संज्ञासूत्रत्वं। हाँ। हाँ धन्यवादः। अस्तु अस्तु प्रणाम। जैसे एक आपको वेबसाइट डिजाइन करना है अथवा एक लेख लिखना है, तो आपने दो लोगों ने मिलकर के लेख लिखा। अगर प्रश्न होगा कि इस लेख को किसने लिखा, तो क्या कहेंगे? जैसे दोनों ने राहुल मिलकर- जी और अभिजीत जी, ये दोनों मिलकर के एक लेख लिखे, दोनों ने मिलकर के लेख लिखा। किसी ने टाइप किया, फिर दोनों ने विचार किया, फिर दोनों ने लिखा, लेख लिख करके छप गया लेख। अब यदि प्रश्न हो इस लेख को किसने लिखा, तो क्या कहेंगे? दोनों ने मिलकर लिखे। दोनों। जैसे काशिका ग्रंथ के लेखक कौन है? पावन जयादित्यो। हाँ, वामन, क्योंकि दोनों ने लिखा है ना। हाँ तो काशिका ग्रंथ दोनों के द्वारा निर्मित है कि नहीं? हाँ है। तो उसी प्रकार शक्ति ग्रह स्वातंत्र्येण आदिरंतेन सहायता नहीं कर रहा, अ के सहकार से ये प्रत्याहार निर्माण करने का फैक्ट्री है। वो कच्चा माल होता है ना, हाँ हाँ वो कच्चा माल नहीं उपलब्ध होगा तो कोई चीज, बिस्किट बनाना है, आटा चीनी दूध इत्यादि से बिस्किट बनता है। ये आटा चीनी दूध न मिले तो बिस्किट बनेगा? नहीं बनेगा ना। तो बिस्किट बनाने वाला मशीन है, बिस्किट बनाने वाला समझ जाइए मशीन है आदिरंतेन सहायता, रॉ मटेरियल है वो। चीनी घी और आटा वो सब है तो वो नहीं मिलेगा तो बिस्किट बनेगा? नहीं मिले, नहीं बनेगा। हाँ, तो ऐसा समझ लीजिए। हाँ हाँ और ठीक है। नए छात्र कुछ नहीं पूछते हैं, सब समझ जा रहे हैं। आज 2-3 दिन हुआ, नए लोग कुछ नहीं पूछे हैं। गुरु जी एक बात, वो जो स्वघटक वर्णनिष्ठ अनुयोगिता निरूपक सादृश्य प्रतियोगित्वेन विवक्षित वर्णनिष्ठ अंत्यावयव एक है और एक आद्यावयव है। बिल्कुल उतने अंतर है, उतने अंतर है और कुछ नहीं है। हाँ, वो जो अद्यावयवता निरूपक समुदाय घटकत्व है और एक है अंत्यावयवता निरूपक समुदाय घटकत्व। बस उतने हैं, कठिन नहीं है। अच्छा, हाँ वही देख रहा था। ठीक है दोनों ही लगेगा, मतलब दोनों को दोनों ही लगेगा। हाँ, दोनों ही लगेगा। ठीक है, ओके। तर्हि समापयामि। नत्वा फणीशं नागेशस्तनुते अर्थप्रकाशकं मनोरमो मार्धदेहं लघुशब्देन्दुशेखरम्। श्रीगुरुभ्यो नमः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमामि।